నారాయణీయం దశకం 54. त्वत्सेवोत्कर्षौ भरिर्नाम पूर्वं कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनं व्राते स्नेहवान् भोगलोले ताक्ष्यं साक्षादैक्ष्यताग्रे कदाचित् त्वद्वाहं तं सक्षुदं तृक्षसूनुं मीनं कञ्चिजक्षतं लक्षयन् सः तप्तचित्ते सप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालीयक्षेलदर्पात् सर्पाराते कल्पितं भागमस्नन् तेन क्रोधात् त्वत्पदाम्बोजभाजा पक्षक्षिप्तस्तद्धुरापं पयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षावीक्षताक्षेलवेगात् पक्षिव्रातः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातम् काले तस्मिन्नेकदासीरपाणिं मुक्त्वा याते यामुनं काननान्तम् त्वय्युद्धाम ग्रीष्म भीष्मोष्मत्तप्ता गोपालाव्यापिबन्श्वेलतोऽयम् नस्य जीवान् विच्युतान् क्ष्मात्तलेतान् विश्वान् पश्यन्यच्युत त्वं दयाद्रः प्राप्योपान्तं जीवयामासिथक्राक् पीयूषां वो वर्षिभिः श्रीकटाक्षैः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वत्युत्थिता गोपसङ्गाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्वितन्तः तामालिङ्गन् दृष्टनानाप्रभावाः गावच्चैवं लब्धजीवाक्षणेन स्वीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागावौरुः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्तः काचिदानन्दमूर्छा आश्चर्योऽयं क्षेलवेगो मुकुन्दे त्युक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गैरस्तरोगांस्तनोषि तादृग्भूतस्वीतकारुण्यभूमा रोगात् पाया वायुगेहादिवास